हरि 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 गोविन्द श्री हरि हरि गोविन्द। कटाक्षस्तबकः। लक्ष्मीवदनलावण्य सुदोदधिकृतोदयः कल्पवृक्षः कटाक्षात्मा काङ्क्षितानि करोतु नः। लक्ष्मीवदनलावण्य सुदोदधिकृतोदयः कल्पवृक्षः कटाक्षात्मा काङ्क्षितानि करोतु नः। क्षमा कुमारी क्षणमीक्षणं त्वं यदृच्छयान्यस्यसि यत्र जन्तौ स ईक्षणानां त्रयमष्टकं वा सहस्रकं वा सहसा ददाति। अम्बस्तोकालोकसुताशीकरलेशैः अङ्गं जन्तोरार्द्रयसे यस्य स एषः। हस्तात् स्वीयात् वारणमस्ताश्च गलद्भिः दानाम्बोभिः पङ्किलगेहाङ्कणभूः स्यात्। त्वद्वीक्षणामृत कणोऽपि न एषु तेषां सद्मानि जीर्णशिथिलशतिराब्धिरक्तैः अभ्रच्युतैरुदगबिन्दुभिरश्रुमिश्रैः जम्बालितानि जगदम्बचिरं भवन्ति। कनकशिबिकारूढाः प्रौढादिराज्यपदे स्थिताः कतिचिदुलमन्यादन्याश्चरन्ति यदिन्दिरे यदपि च वहन्त्येनाधीनाः परे फलमम्भ तत्। द्वयमपि तव स्तोक आलोकान्वयव्यतिरेकयोः जडं मामप्यार्थं जननि शिशिरापाङ्गविसरैः कृपापूरस्मेरैः क्षणमिह कृतार्ति कुरु मुदा। ततः को वा दोषस्तव भवति दैत्यारिदयिते मरौ वा मेरौ वा भगवति समं वर्षति घनः। द्वारि द्वारि दुरीश किङ्करकृतैः आतङ्गदैः हुङ्कृतैः अप्युच्चैरतिमात्रवेत्र परुषा गातैरनुच्चाटितः। दुर्दारिद्र्यदशापिशाचनिचयो दूरात् समुत्सार्यते देवि त्वत्करुणा कटाक्षतटिनी स्नानार्जवेनादुना। शुचौ वंशे जन्म श्रुतिनयमतिर्मातरतुला विकम्पा सम्पत्तिः विशतमविगीता च कविता प्रपत्तिर्दैत्यारौहितपरमपत्यं शुभयशः विवर्था सप्तामी ध्रुवमसदृशां तावकदृशाम्। अलमलमनुसृत्य स्वामिनी ज्ञानवीहान् अकलितबहुमानान् अन्वहं किं पचानान् शरणमुपगतं मां चारुकारुण्यतुङ्गैः स्नपय जननि सम्पन्नृत्तरङ्गैरपाङ्गैः। कृती वसुमती पतीन् कृतचटुस्तव सेवतां दिशस्फुटमटाट्यतां दिशतु दातु वादेदृशम्। जबद्वपि मनून् बहून् जलनिधे सुते यस्तु ते दृशामिह दया स्पृशामविषयो दरिद्रातिसः। कृपणदशापिशाच गणमोचन वेत्रलताः मधुरिपुभक्तिवल्ली परिवृद्धि सुधाम्बुदराः हृदयतमो विमोक्ष हिमदामकराः कमले भगवति नः पुनन्तु भवदीयकटाक्षलवाः। उदिता दुग्धाब्धेर्कुवलयपरीतापशमनी पदे विष्णोर्भान्ति रजनिचरचक्रव्यसनधा दिशन्ति सार्वज्ञं भजति शिरसा क्वापि कमले शुभालोकैः शोकं हरतु शशिलेकेव भवति। दूराजावसथाभिधाननिरयद्वाराग्रजाग्रन्नर क्रूरालापशराः दिव्यतिकरं दूरान्निराकुर्वतीः पारावारसुते तरङ्गयमयी स्मेराम्बुजस्पर्धिनीः घोरापारसमस्तदुष्कृत परिहाराय धीरादृशः। अघटितघटना पटीयसीते हरिगृहिणी प्रकटा कटाक्षरेखा स्थिरवसुमवनीपकं विधत्ते जननि वनीपकमेव हन्त जन्तुम्। नयने पणीन्द्रशयनेश्च नायिके यदि नाददासि सुदिनाब्जशोभने बलभेदनोऽभिनलभेद सम्पदं मरुतामयेत मरुतामपि स्थली।
करुणारसेन वरुणालयात्मजे म्रदिमानमेत्य यदि मामवेक्षसे मलिनात्मनापि कलिना क्रियेत किं मम किं करोतु यम किं करोपि वा मामपाङ्गलहरी गरीयसि तावकी स्पृशतु देवकी स्नुषे अन्तकस्य तुरुषा कषायिता मा पतन्तु मयि दृष्टिवृष्टयः बन्धुरगुणे कृपणबन्धुमनपायम् सिन्धुतनये तव कटाक्षमकरन्तम् इन्दुकरवृन्द जडचन्दनमहीभृत् कन्दरमरुच्छिशिरसुन्दरमुपासे आर्तिं लुम्पध्वम्ब तवापाङ्गसुधात्मा गङ्गासैषा चित्रगतिर्वर्जितभङ्गा नेत्री सोषं प्रत्युत पद्मे भवमेव प्राज्ञानां या भासितरूपं च विधत्ते उच्चघोरकनभाप्युदयं ते वीक्षितम् मनुमहे मकरन्दम् यत्र तल्लघति षट्पदमन्त्रः तत्र भाति शतपत्रगृहे यत् यक्षश्री जननचनैस्तवावलोकैः लक्ष्मीश्री क्षयपिशुना निरस्यमाना नालीका सनलिपिरप्यलीकलिना नालीका भवति नृणां प्रदीपगत्या दुग्धाब्धिकन्ये त्वदपाङ्गभृत्या विद्धादिपद्यादिपदाभिषिक्ताः हृद्धापयुक्तास्तव देव्यभक्ता मर्त्या जगत्यां विलपन्ति रिक्ताः वीक्षितानि तव वारिधिः कन्ये यत्र पालित जगन्ति लघन्ति चित्रमत्र सपरत्र च देहि शब्दमपहाय चकास्ति तव देवि पठुर्नटः कटाक्षः गुणवत्तालसदुच्छ्रयः स नूनम् ननु नर्तयते सरस्वतीं यः सततं संसृत मञ्जुलास्य रङ्गे भावत्कैर्भगवती कज्जलानुविद्धैः कृष्णो यैर्भवति विदुः कटाक्षपूरैः तल्लेशैरधिगतमश्रियां निधानैः मालिन्यं हरसि विचित्रमान्तरं नः विकस्वरामोदभरं वितन्वति पुरो वसन्तं प्रतिदागमाञ्जिता कटाक्षवल्ली तव माधव प्रिये प्रसौत्यनन्तं सुमिताभ्यसौ बलम् न विप्रयोगी व्यसनाय कल्पते न मार्गणानां सहते च पञ्चतां भवं जभात् प्रत्युतदन्तहीत्ययं जयत्यपाङ्गास्तव चित्रमिन्दिरे विकचकमलशोभा विप्रमोद्भूति सीमा विदुमिह सदुपास्यं तन्वती सुप्रसन्नं शरदिव तव वीक्षा शार्ङ्गिनः प्राणकान्ते शमयतु किल मेघाडोपमुजृम्बितापम् नित्यामेव विभूतिमम्ब ददतो निर्व्याजबन्धोर्भवत् दिव्यापाङ्गलवस्य वर्णनविदौ को लब्धवर्णो भुवि जुश्चोदृश्चिविरश्च बिश्चदिसृभिः प्रायः सहस्रेण वा देवि द्वादशभिश्च दैवतगणो यस्मै चिरं तिष्ठते तत्तादृक्षकटाक्षकङ्कटधर श्रीवेङ्कटाद्रीशितुः प्राणप्रेयसि भूयसिं प्रभजते शौर्याभिमुख्य श्रुतिम् सत्कीर्त्या सह सामरोत्तमजयं प्राप्तस्तवोपाश्रितः वाग्बाणैर्न विहन्यते क्षितिभुजां निर्जित्य नित्यद्विषः यावद्भावत्कवीक्षा विशति तनुपृतामिन्दिरे मन्दिरेषु व्यक्तं नृत्तं विधत्ते धनपति विभवादुत्तरावित्तराजिः द्वारे तारेश कौराः तुरगपरिबृढा बन्धुरा सिन्धुरा वा गर्वात् गुष्यन्त्य गर्वाप्युदयमतिमुखं राजते राजतेजः धन्यः कश्चित् जगति विषयस्तावकालोकितानाम् अत्रामुत्राप्यखिल जननी प्राप्य गोत्रादिकृत्वम् सत्सन्तान प्रभव सुमनः सेवया मोदशाली जैत्रस्थानं किमपि भजति श्रीमधुच्चामरं च
शय्योत्थायं जननिधनिनां वासमासाय मित्थं गत्वा गत्वापि अनुतिनमनुच्छिन्नतृष्णोद्गमोऽहं हृत्यापाङ्गमिव भवदवप्लोष शान्त्यैरमे त्वां हृद्यापाङ्गां मधुरिपुवशीकारविद्ये प्रपद्ये वितन्वन्त्यामिष्टं विविधमचिरादिक्षणलवैः भवत्यां जाग्रत्यां भगवति नरान् सेवितुमनाः क्षरन्तीमभ्यर्णे कमलसुरभिस्वादु सलिलां स्रवन्तीमुल्लङ्घ्य श्रयति मृगतृष्णामतितृषा अजीर्यदगनाशनं दृढगदाकरं देवि यत् पुराणमपि पूरुषं पुनरलङ्घनं पुष्यति तदेतदिह पातु नस्तव कटाक्षदिव्यौषधम् पणीन्द्रशयजीविके भव विपन्मया धामयात् दुर्लङ्घसंसृति दुरर्णवकर्णधाराः सम्पद्वधू सदतनर्धनसूत्रधाराः अज्ञानकानन विदारकुटारधाराः पद्मे जयन्ति भवदीयकटाक्षधाराः स्वादुशीतलदयारसपूर्णं सेवितं द्विजवरैरमृतोत्कैः देवि तावककटाक्षतटाकं विश्वताप विगमाय विगाहे करुणया कलशोदधि कन्यके जडतमेष्ववलोकमगापहं वितनुषे सकृतेषु पुनस्तनोति अनवलोकमदन्यधुरासदम् देवि कटाक्षलवस्तव रिक्ते सम्पदमादिप्तेऽपि निदत्ते सिन्धुकुमारि तथाप्यतमस्के सिद्ध्यति तत्र समाधिरतृप्ते प्रागेव स्यात् प्रार्थितार्थस्य सिद्धिः पश्चादम्ब त्वत्कटाक्षोपलम्बः दृष्टान्तो नस्तत्र ते दृष्टिपातात् प्रागम्भोधिं लङ्घयन् पावमानिः वक्षोरक्षे शार्ङ्गिनस्थूललक्षे तत्तादृक्षे जाग्रति त्वत्कटाक्षे सूनश्रीभिः सान्द्रग्रन्थे परोक्षे कुर्यादास्तामल्पदी कल्पवृक्षे रचयति तव वीक्षा नूनमग्नेऽपि रक्षां दुरितचरितभेदी देशिको मन्त्रवादी तदिह गलितमोहो द्रागयं पद्मगेहे विषयरुचिपिशाची विक्रियाभिर्व्यमोची जगदम्ब तवापाङ्गो जलजातशरः प्रपुष्ठमधुकालः कमले कथय कथं वा करोत्यसौ सर्वमङ्गलेनाप्तिम् तिष्ठन् त्वष्टम एव भूसुतशनि प्रष्टाश्च दुष्टाग्रहाः पाले कामपि लिखितु जगतः स्रष्टापि कष्टां दशाम् ते किं कुर्युरपाङ्गतो मयि सकृत् देवि त्वयाङ्गीकृते नीहारोणकरस्तमम्बरमणे लीलाम्बुजं बाधते विजयापजयौ रमे भवेतां त्वदपाङ्गान् वयतद्विपर्ययाभ्याम् अजयत्तव वीक्षया हनूमान् अधिलङ्कं विकटाक्षराक्षसौगम् प्रतिगोष्णमधीशितुर्न पद्मे भवदीक्षा विषयं प्रवेष्टुमीष्टे त्वदपाङ्गसुधार्द्रितस्तुषारी भवदग्निर्हनुमानिह प्रमाणम् कटाक्ष प्रत्यूषे तव मिशिति कंसारिदयिते तमः शाम्यत्यन्तर्गतमपि च सूर्याकलनतः स्वयं दोषोन्मेषो विरमति पुनः सारसवन श्रियः सम्पद्यन्ते दिवि च भविता भासनमपि सुरभिस्तनुते तवावलोकः सुमनः सम्पदमम्ब भूमिजानाम् अविपल्लवतां विधाय पुष्णाति अपि चामोदम् अदीप्तिकाननानाम् कमले गभीर करुणाजलधे त्वयि मन्धरक्षण विकासि हृदि कलितोदया मृदुकटाक्षसुधा प्रतयत्यसौ सुमनसां प्रमदम् प्रतिगानलं भुजगशैलपतेः प्रशमं नयन्त्यदितरां शिशिरा कमलालये तव कटाक्षजरी विदुनोतु मे वृजिनतापपरम्
दृशोलेशं देयाः त्रियुगसखिधेयं कियदिदं महोदारायास्ते मम तु सुमहानेश विभवः कणानत्रद्विद्रान् गणयति न वारां जलधरः प्रपद्यन्ते शुक्तौ परिणतिममी मौक्तिकतया बिलेशय कुलेश भूधरपति प्रिये त्वद्धया तरङ्गितमपाङ्गितं धृतवदश्चिरं दृश्यते विकस्वर पिकस्वर व्यतिकर स्फुरन्निष्कुटम् नटत्युवधि नूपुर क्वणितसुन्दरं मन्दिरम् नारायण प्रणयिनी त्वमपाङ्गदुग्ध दाराभिराभिरभिषिञ्च दयाम्बुदे मां स्मेरानवद्य निरुपाक्य सुखं यतो मे स्वाराज्य भाग्यम् अपि सेत्स्यति शाश्वतं तत् भो भूप भूमौ भ्रम भीम पाप भूमेति मे मूर्ध्नि लिपिं विधातुः पवर्गगर्भां परिमृज्य पद्मे लिकस्य पाङ्गैरपवर्गगर्भाम् यं त्वं देवि निरीक्षसे यदुपथे कान्ते दृशा तादृशा तत्र स्तोत्र गिरश्चरन्ति विदुषां तत्रैव चित्रा गुणाः तेनैव व्यपदेशमृच्छति कुलं तस्मै मतिस्तिष्ठते द्रष्टावृश्चमरः स एव न पुनर्धन्यं तधन्यं विदुः अपार संसारतपातपार्ति व्यपाय दच्चायमपास्तदोषम् कृपामरन्धै शिशिरं रमे त्वत् अपाङ्गकल्पद्रुमुपाश्रयामः भावकमार्तिशमनं विरजातरङ्गम् पश्याम्यपाङ्गमखिलाम्ब यथा प्लुताङ्गः पीताम्बरा कलितदीप्तिपदं परार्घ्यम् मुक्तादिभूषितमुपेत्य मुदं दधाति दुर्वर्णमर्णवसुते नमतां ललाटे लोकाम्बलुम्पति कटाक्षजरस्त्वदीयः ते राजताप्युदयिनः पुनरुल्लसन्तीति एतत् करोति हृदि विस्मयमस्मदीये देवि दुर्गतमरौ तव वीक्षा कालिका दिशति काञ्चन वृष्टिम् तस्य सिद्ध्यति सुकीर्तिरुधञ्जत् धीरसस्य विभवश्च ततः स्यात् वरुणालय सार्वभौम कन्ये करुणापाङ्ग मधुव्रतस्त्वदीयः मधुनाशनमेत्य वृत्तिमृच्छन् अधुना नीरज सङ्गतिं विधत्ताम् निद्राजुषां भव विषादमये निशीते स्वापाङ्गमर्पयसि शोभनमौषधं नः चित्रं ततोऽपि जगदम्ब चिरं विनिद्रं वेद्यास्महे विगत दुःखपदं प्रबोधम् स्वालोकं शिशिरं चिराय नयसे यं याजमानं जनं सम्पश्येन्मधुकाल एव सुमनः सत्त्वावहस्तन्ततः पातो जायतने रजांसि जनयन् वेदोऽतृघूष्मागमः रौद्रालोकगणागमश्च तमसां कर्ता न तत्रास्पदी प्रायः कञ्चिददृष्टवन्तमवनौ पद्मे दृशा स्वीयया संयोज्य प्रसभं क्षणेन तनुषे जन्तुं सहस्रे क्षणम् आदित्सस्य सदृक्पदे त्रिदशनेत्राकारभाजं तमपि येनाङ्गस्वसरीदृशं घटयितुं द्रागीशिषे दुर्घटम् मुखरुचिरसरित्तरङ्गाः स्मितसितशतपत्रलोलकलभृङ्गाः सम्पन्नर्तनरङ्गा जयन्ति जगदम्ब तावकापाङ्गाः मुखरुचिसरित्तरङ्गाः स्मितसितशतपत्रलोलकलभृङ्गाः सम्पन्नर्तनरङ्गा जयन्ति जगदम्ब तावकापाङ्गाः इति श्रीमद् वेङ्कटाध्वरी विरचिते श्रीलक्ष्मीसहस्रे कटाक्षस्तबकः पञ्चमः। हरि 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 गोविन्द श्री हरि हरि गोविन्द हरि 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 गोविन्द श्री हरि हरि गोविन्द जय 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 गोविन्द।